पर देश का पहला चैनल, देश का अपना चैनल। राजस्थान तेलंगान राज्ययोः अद्य पुनः मुख्यनेतारः प्रचारार्थं यास्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी, अमित शाह, जेपी नड्डा च राजस्थाने कुर्युः जनसभाः। कांग्रेस दलं, बीएसपी दलम्, अन्यदलानि च प्रचारे संलग्नानि सन्ति। कांग्रेस दलम् अद्य राजस्थानस्य निर्वाचनघोषणापत्रं ख्यापयेत्। राहुल गान्धेः उदयपुरे भवेत् जनसभा। तत्रैव दलस्य वरिष्ठनेता अद्य जयपुरे कुर्यात् पत्रकारवार्ताम्। ओडिशा यात्रायाम् अद्य राष्ट्रपति पदासीना द्रौपदी मुर्मुः बादाम पहाड़ इत्यत्र त्रिभ्यः नूतन रेलयानेभ्यः हरितपताकां प्रदर्शयेत्। रायरंगपुर डाक प्रभागस्य कौशल प्रशिक्षण केन्द्रस्य च कुर्यात् उद्घाटनम्। भारत ऑस्ट्रेलिया देशयोः विदेशमन्त्रिणोः दिल्ल्याम् अद्य विदेशमन्त्रिस्तरीय प्रारूप संरचना वार्ता। रणनीतिक सहभागितायां क्षेत्रीय अन्ताराष्ट्रीय प्रकरणेषु भवेत् संवादः। इस्राएल हमास संघर्षे चर्चार्थं ब्रिक्स देशानाम् आपत्कालीनम् आभासीयोपवेशनम् अद्य। दक्षिणाफ्रिका देशस्य राष्ट्रपतिः कुर्यात् उपवेशनस्य अध्यक्षताम्। संयुक्त राष्ट्र महासचिवः अपि स्यात् सम्मिलितः। गोवा राज्ये भारतीय अन्ताराष्ट्रीय चलचित्र महोत्सवे अद्य 75 क्रिएटिव माइंड्स ऑफ टुमारो इत्यस्य उपक्रमस्य भवेत् उद्घाटनम्। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः कुर्यात् शुभारम्भम्। ऑस्ट्रेलिया दलं विरुध्य आयोज्यमानायाः 25-प्रतिविंशति प्रतियोगिता श्रृङ्खलायाः कृते भारतीय दलस्य नायकत्वं सूर्यकुमार यादवः सम्भालयिष्यति। तत्रैव दलस्य उपनायकत्वेन ऋतुराज गायकवाड घोषितं गतः। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् जीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः। राजस्थाने आयोक्ष्यमाणाय विधानसभा निर्वाचनाय भारतीय जनता पार्टीति दलं सतीव्रं प्रचारं समाचरति। अत्रान्तरे प्रधानमन्त्री नरेन्द्र मोदी स्वीयं प्रचाराभियानम् इतोपि तीव्रं कृतवान्। अद्य राज्ये प्रधानमन्त्रिणः अनेकाः नैर्वाचनिकसभाः आयोजयिष्यन्ते। अत्र क्रमे प्रधानमन्त्री सर्वादौ अन्तास्थले एकां विशालजनसभां सम्बोधयेत्। ततः अनन्तरं प्रधानमन्त्री कोटास्थिते दशहरा प्राङ्गणे अपि जनसभाम् उद्घोषयिष्यति। त्रिषु जनपदेषु व्यापृतेषु 10 आसनेषु निर्धारितानां भाजपादलप्रत्याशिनां समर्थने प्रचारार्थं प्रधानमन्त्री नरेन्द्र मोदी मध्यान्तरं करौली स्थलं प्राप्स्यति। तत्र प्रधानमन्त्री करौली गंगापुरमार्गे स्थिते सिद्धार्थ सिटी इत्यत्र एकां जनसभां सम्बोधयिष्यति। ततः अनन्तरं सायं 6 वादने प्रधानमन्त्री मोदी जयपुरे प्रचारयात्रां समाचरिष्यति। भवद्भिः अवधेयं यत् राजस्थानस्य सर्वेभ्यः आसनेभ्यः एकस्मिन्नेव चरणे नवम्बर मासस्य 25 दिनाङ्के मतदानम् अनुष्ठास्यते। चतुर्दिनानन्तरम् आयोक्ष्यमाणाय राजस्थान विधानसभा निर्वाचनाय भाजपादलस्य सर्वे अपि वरिष्ठाः नेतारः मतदातॄन् आकृष्टुं सजवं प्रयत्नं विधीयमानाः सन्ति। अत्र क्रमे अद्य केन्द्रीयमन्त्री सहकारिता मन्त्री अमित शाह अद्य राज्ये अनेकाः जनसभाः सम्बोधयिष्यति। तत्र सर्वादौ अमित शाह किशनगढ़े स्थिते खैरथल स्थले विधानसभा प्रत्याशिनः समर्थने जनसभां सम्बोधयिष्यति। ततः अनन्तरं सः सीकरस्थले अपि समानमेव समाचरिष्यति। मध्यान्तरं यावत् अमित शाह झुंझुनूस्थले अथ सायं 5 वादने सवाई माधोपुर इत्यत्र प्रचारयात्राम् आचरिष्यति। तत्रैव भाजपादलस्य राष्ट्रीय अध्यक्षः जेपी नड्डा अपि अद्य राजस्थानस्य सीकर जनपदस्य धोद फतेहपुर विधानसभासनेषु नियतानां भाजपा प्रत्याशिनां समर्थने विशालां जनसभां सम्बोधयिष्यति।
मध्यानन्तरं जेपी नड्डाः बीकानेर स्थले प्रचारयात्रां करिष्यति। राजस्थान विधानसभा निर्वाचनमुद्दिश्य सत्तारूढं कांग्रेस दलमध्ये स्वीयं घोषणापत्रं प्रकाशयिष्यति। सूचनानुसारं कांग्रेस दलस्य राजस्थान प्रभारी सुखजिंदर हरसिंह धावाः, मुख्यमंत्री अशोक गहलोतः, कांग्रेस दलस्य प्रदेशाध्यक्षः गोविंद सिंह डोटासराः, घोषणापत्र समितेः अध्यक्षः सीपी जोशी अथ पूर्व उपमुख्यमंत्री सचिन पायलट इत्येषः जयपुरे घोषणापत्रं प्रकाशयिष्यन्ति। ध्येयं यत् राज्ये भाजपा दलेन पूर्वमेव स्वीयं संकल्पपत्रं प्रकाशितमासीत्। एतदतिरिच्य अद्य कांग्रेस नेता राहुल गान्धिः उदयपुरे जनसभां समाचरिष्यति। दलस्य अध्यक्षः मल्लिकार्जुन खड़गेः अथ प्रियंका गान्धिः अपि तत्र राज्ये सततं प्रचारं समाचरतः। तावत् कांग्रेस दलस्य अनेके वरिष्ठाः नेतारः अद्य राजस्थानस्य प्रमुखेषु स्थलेषु वार्ताहरान् सम्बोधयिष्यन्ति। तेलंगाना विधानसभा निर्वाचनाय प्रचाराभियानं चरमं स्पृशति। वरिष्ठः भाजपा नेता अमित शाहः कृषकान् समाश्वासितवान् यत् राज्ये भाजपा दलं विजये चेत् हरिद्रा कृषकेभ्यः लाभप्रदं मूल्यं प्रदास्यति। सः उक्तवान् यत् राज्ये प्रवर्तमान प्रशासनं हैदराबाद मुक्तिदिवसं नैव परिपालयति। भाजपा दलं जयते चेत् मुक्तिदिवसः आधिकारिकतया आमानयिष्यते। तत्रैव बीआरएस प्रमुखस्य अथ मुख्यमन्त्रिणः के चंद्रशेखर रावस्य अपि राज्ये प्रचाराभियानं प्रचलति। अथ एमआईएम प्रमुखः ओवैसी अपि पदयात्रा पुरस्सरं जनान् स्वदलपक्षे मतदानाय सम्पर्कं साधयति। ओडिशा यात्रायां राष्ट्रपतिपदासीना द्रौपदी मुर्मु अद्य पहाड़पुर ग्रामे कौशलप्रशिक्षणकेन्द्रस्य शुभारम्भं कुर्यात्। तथा राष्ट्रपतिः बादाम पहाड़ रेल स्थानकम् उपेत्य हरितध्वज प्रदर्शनपुरस्सरं रेलयानत्रयं समारप्स्यति। सममेव राष्ट्रपतिः नव रायरङ्गपुर डाक मंडल इत्येतस्य अपि उद्घाटनं करिष्यति। रायरङ्गपुरे डाक मंडल इत्येतस्य स्मारकपृष्ठमपि प्रकाशयिष्यति। अनन्तरं राष्ट्रपतिः द्रौपदी मुर्मुः बादाम पहाड़ रेल स्थानकस्य पुनर्विकासस्य आधारशिलां स्थापयिष्यति। अत्रान्तरे बादाम पहाड़ शालीमार एक्सप्रेस इत्येतस्मिन् रेलयाने बादाम पहाड़तः रायरङ्गपुरं यावत् राष्ट्रपतिः यात्रामपि करिष्यति। एतदतिरिच्य राष्ट्रपतिः द्रौपदी मुर्मुः बुर्ला स्थितस्य वीर सुरेंद्र साई प्रौद्योगिकी विश्वविद्यालयस्य 15 वार्षिक दीक्षांत समारोहे सहभागितां समाचरिष्यति। भारत ऑस्ट्रेलिया देशयोः विदेशमन्त्रिणोः अद्य नवदिल्ल्यां चतुर्दशतमी विदेशमन्त्रिस्तरीय प्रारूपवार्ता भवेत्। अस्यां वार्तायां परस्परहितस्य क्षेत्रीय वैश्विक प्रकरणेषु अपि विचाराणाम् आदानप्रदानं भवेत्। तत्रैव ह्यः सोमवासरे भारत ऑस्ट्रेलिया देशयोः मध्ये द्विपक्षीय रक्षा रणनीतिक सम्बन्धान् दृढयितुं नवदिल्ल्याम् उभयोः देशयोः मन्त्रिस्तरीयं वार्तोपवेशनम् अभवत्। रक्षामंत्री राजनाथ सिंह, विदेशमंत्री डॉक्टर एस जयशंकरः, ऑस्ट्रेलिया देशस्य उपप्रधानमंत्री रक्षामंत्री रिचर्ड माल्स, विदेशमंत्री पेनी वोंगः वार्तायाम् आसन्। रक्षामंत्री राजनाथ सिंह उक्तवान् यत् उभौ देशौ दृढौ भवतः। तत्रैव ऑस्ट्रेलिया देशस्य रक्षामंत्री रिचर्ड माल्स स्वसंबोधने उभयोः देशयोः लोकतांत्रिक परंपरा विषये ख्यापितवान्। India and Australia are pursuing a comprehensive strategic partnership. Cooperation between our two countries has been consistently deepening as well as diversifying. More so since our inaugural 2+2 ministerial meeting in New Delhi in August 2021. Whether it is defense, trade, education, science and technology, or people-to-people ties, we continue to see an upward trajectory across all spheres of our bilateral cooperation. There is a consensus on both sides that is a strong India-Australia partnership will augur well. इस्राएल हमास देशयोः संघर्षे मध्यपूर्वस्थितो ब्रिक्स देशानाम् आपत्कालिकम् आभासीयोपवेशनम् अद्य आयोजितं भवेत्। दक्षिण अफ्रीका देशस्य राष्ट्रपतिः सिरिल रामफोसा उपवेशनस्य अध्यक्षतां कुर्यात्।
ब्रिक्स अर्थात ब्राजील, रूस, भारत, चीन, दक्षिण अफ्रीका देशान् समेत्य आमन्त्रित देशानां प्रतिनिधयः गाजा क्षेत्रे वर्तमान मानवीय संकटे संयुक्त वक्तव्यं प्रदद्यात्। संयुक्तराष्ट्रस्य महासचिवः एंटोनियो गुटेरेसः उपवेशने भागग्रहणं कुर्यात्। तत्रैव रूस देशस्य राष्ट्रपतिः व्लादिमीर् पुतिनः अपि उपवेशने सम्मिलितः स्यात्। देशस्य विभिन्न राज्येभ्यः केन्द्रशासितप्रदेशेभ्यः चिताः 75 युवप्रतिभाशालिनः चलच्चित्रकाराः कलाकाराः च गोवा राज्ये अन्ताराष्ट्रिय चलच्चित्रमहोत्सवस्य 54तमे संस्करणे भागग्रहणं कुर्वन्ति। केन्द्रीय सूचना प्रसारणमन्त्री अनुराग सिंह ठाकुरः अद्य 75 क्रिएटिव माइंड्स ऑफ टुमारो इत्येतस्य उपक्रमस्य आरम्भं कुर्यात्। युवभ्यः चलच्चित्रनिर्माणक्षेत्रे भविष्ये उत्कृष्ट चलच्चित्रकारः कलाकारः वा निर्माणाय अत्र मञ्चं कल्प्यते। 600 आवेदनेषु चितेभ्यः 75 प्रतिभागिभ्यः केन्द्रीयमन्त्रिणा सह संवादाय अवसरः मिलिष्यति। बम्बोलिम् इत्यस्य श्यामाप्रसाद मुखर्जी क्रीडाङ्गणे अयं महोत्सवः आयोज्यते। ऑस्ट्रेलिया दलं विरुध्य आयोज्यमानायाः 25-20 प्रतियोगिता शृङ्खलायाः कृते भारतीय क्रिकेट दलस्य घोषणा समाचरिता। नवंबर मासस्य 23 दिनाङ्कतः आयोज्यमानायां क्रीडा शृङ्खलायां भारतीय दलस्य नायकत्वं सूर्यकुमार यादवः सम्भालयिष्यति। तत्रैव दलस्य उपनायकत्वेन ऋतुराज गायकवाडः घोषितं गतः। अत्रान्तरे शिवम दुबे आवेश खानयोः अपि भारतीयदले पुनः प्रवेशः सञ्जातः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। विधानसभा चुनाव की जंग, क्या है इन चुनावी राज्यों में लोगों के सवाल, क्या है नेताओं के दावों की हकीकत। चुनावी राज्यों में